एवं मे सुतं परभावन्तं पुरीसं मङ्गलानि कसबासोऽयन्नं परिपुच्छति तं शृणोम वा खोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निदशीली सभाशीली अनुत्थत च यो नारो अलसको कोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नकं गतयोपानं बाहु सन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसावादेन वंसेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनापने च भोजने अत्तनमुपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थिधुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् शहीदार असन्तुष्टो वेश्या सुपदुस्सति दिशसु परधर्मीषु तं परभवतो मुखम् अतितायोब्बानो पोसो अनितितिं वरुत्थनिं तस्सायिस्सन सुप्पातीतं परभवतो मुखम् ईशारसविमानी सा कोधन्नस्य सब्बादानिकं विगतं पक्युपत्थितं तं परभवतो मुखम् मिट्टाडुभि असन्तो सुथठोऽधिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभवा उत्तमायावो ये पकसिता न जक्य परभवो होति कं मन परभवो होति एवं मे सुतं परभावन्तं पुरीसं मङ्गलानि कसबासोऽयन्नं परिपुच्छति तं शृणोम वा खोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निड्ढशीली सभाशीली अनुत्थत च यो नारो अलसको कोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नकं गतयोपानं बहु सन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा
सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो च यो नारो लड्ढं लड्ढं विनसेति तं परभवतो मुखम् शहिदारे असन्तुतो वेसियसु पडुस्सति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायो बानो पोसो अनितितिं बरुत्थानिं तसा इस्सना सुप्पाति तं परभवतो मुखम् इस्सरसा विमानिसा कोढन्न स सब्बदानिकं विगतं पक्युपत्थितं तं परभवतो मुखम् निट्टाडुभ्भि असन्तोषो थद्धो अतिमनिनारो सङ्गाहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् अस्तं धम्मं रोचेति तं परभवतो मुखम् एते परभव उत्ता मायवो ये पकसीता न जच्चा परभवो होति कम्मन परभवो होति परभावन्तं पुरीसम् मङ्गलानि कसबसो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुद्धता च यो नारो अलसकुकोधपन्ननो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नकं गतयो बाणं पूसन्तु न भारती तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसवादेन वञ्चेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो च यो नारो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् शहिदरे असन्तुष्टो वेसियसु पडुस्सति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायो पानो पोसो अनितितिं बरुत्थानिं तस्सा इस्सना सुप्पाति तं परभवतो मुखम् इस्सरस्य विमानि स कुधन्नस्य सब्बदा नित्यं विगतं पच्युपत्थितं तं परभवतो
भवतु मुखम् नित्तडुभियसन्तोषो तद्धोतिमनिनारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्सपि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते परभवा उत्तमायवो ये पकासितन जज्ज परभवो होति कम्मन परभवो होति एवं मे सुतं परभावन्तं पुरिसम् मङ्गलानि सबसो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सपि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् निद्राशीली सभाशीली अनुत्थतत्सयो नरो अलसकुकोढापन्नानो तं परभवतु मुखम् यो मतरं पितरं वा जिन्नकं गतयो बाणं बहु सन्तो न भारति तं परभवतु मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पीवनिब्बकं मुसवदेन वञ्चेति तं परभवतु मुखम् बाहुबन्धे च सम्पन्ने अनपाने च भोजने अत्तनमुपजीवेति तं परभवतु मुखम् असन्तस्सपि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरो लड्ढं लड्ढं विनाशेति तं परभवतु मुखम् सेहिदरे असन्तुष्टो वेसियसु परुसति दिशसु परदरिमे सुतो तं परभवतु मुखम् अतितयोब्बानोपोसो अनितितिम्बरुत्थानि तस्सैस्सन सुप्पाति तं परभवतु मुखम् इसरसविमानि सा कुठन्नसा सपदनित्यं विगतं पक्योपत्थितं तं परभवतु मुखम् मिट्टादुभ्यसन्तोषो तद्धो अतिमाने नारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्सपि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते पराभव उत्ता मया वो ये पकसिता न जक्क परभव होति खम्माना परभव होति
एवं मीसूतं परभवन्तं पुरीशम् मङ्गलानि कसवसुयन्नं परिपूजति तं सुनोमवाखोथवा असन्तस्सपि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थता च यो नरो अलसको क्रोधपन्नानो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नकं गतयो वनम् बाहुसन्तो न भरति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिब्बकं सावदेन वञ्चिति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्सपि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इति धुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरो लड्ढं विनाशति तं परभवतो मुखम् शहीदरे असन्तुतो वेश्यसु पडुसति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायोपानो पोषो अनितितिं वरुत्थानिं तस्स इस्सन सुप्पतितं परभवतो मुखम् ईश्वरस्य विमानि सा क्वधन्न सा सब्बदनिकं विघतं पक्षुपत्थितं तं परभवतो मुखम् मिट्टडुपि असन्तोषो थद्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सपि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव उत्तमयवो ये पकसिता न जच्च पराभवो होति कम्माना पराभवो होति एवं मीसूतं परभवन्तं पुरीशम् मङ्गलानि कसवसुयन्नं परिपूजति तं सुनोमवाखोथवा असन्तस्सपि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्राशीली सभाशीली अनुत्थता च यो नरो अलसको क्रोधपन्नो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नकं गतयोपानं बहुसन्तो न भरति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि
बाहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभावतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नारो लड्ढं लड्ढं विनाशिति तं परभावतो मुखम् शहिदारे असन्तुद्धो वेश्यासु परुसति दिस्सासु परदरिमेषु तं परभवतो मुखम् अतितायोब्बानोपोषो अनितितिं वरुत्थानिं तसैस्सना सुपतितं परभावतो मुखम् इस्सारसा विमाने सा कोधन्नसा सपदा निक्कविघतं पक्षुपत्थितं तं परभवतो मुखम् मित्ताडुभ्हि असन्तो सुथद्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभावतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव उत्तमया ये पकसिता न जक्का परभावो होति कम्मान परभावो होति एवं मे सूतं परभावन्तं पुरीशम् मङ्गलानि च सभासो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थता च यो नरो अलसको क्रोधपन्नो तं परभवतो मुखम् यो मतरं पितारं जिन्नाकं गतयोब्बानं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पीवनिपाकं मुसवरेण वंसेति तं परभवतो मुखम् बाहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नारो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् शहिदारे असन्तुद्धो वेश्यासु परुसति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायोब्बानोपोषो अनितितिं वरुत्थानिं तसायस्सना सुपतितं परभवतो मुखम् इस्सारसविमानी सा कोध
मनसा सबदानिकं विगतं पट्युपत्थितं तं परभवतु मुखम् मिट्टदुःभियसन्तोषो थद्धो अतिमानी नारो सङ्गहं नदिगच्छति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते परभवा उत्तमय वो ये पखसीता नाजक च परभवो होति कं मन परभवो होति एवं मे सुतं परभवन्तं पुरीशम् मङ्गलानि कसबसु यन्नं परिपुच्छति तं सुनोमवाखो तव असतं धम्मं रोचेति तं परभवतु मुखम् नित्यशीली सभाशीली अनुत्थता च यो नारो अलसा क्रोधापन्नानो तं परभवतु मुखम् यो मतरं पितरं वा जिन्नकं गतयोपनं बहुसन्तो न भरति यो भ्रमणं वा समनं वा अन्नं वा पीवनिपकं मुसवदिना वञ्चेति तं परभवतु मुखम् बाहुबन्धे च सम्पन्ने हनपाने च भोजने अत्तनम् उपजीवेति तं परभवतु मुखम् सुरधुत्तो अक्खधुत्तो चायो नारो लड्ढं लड्ढं विनसेति तं परभवतु मुखम् सेहिदरे असन्तुष्टो वेश्यसु पडुसति दिस्ससु परदरिमेषु तं परभवतु मुखम् अतितायोपनो पोषो अनितितिं तं परभवतु मुखम् ईश्वरस्य विमानिसा कोधन्नसा सपदा निकं विगतं पत्युपत्थितं तं परभवतु मुखम् नित्यदुःभियसन्तोषो थद्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते परभवा उत्तमाय वो ये प्रकाशिता
परभवन्तं पुरीशं मङ्गलानि कसर्वसोयन्नं परिपुच्छति तं सुनोमवाखोतावा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्दाशीली सभाशीली अनुत्थत च यो नारो अलसकुकोढपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नाकं गतयोपानं पौसन्तो न भारति तं परभवतो मुखम् यो ब्रह्माणं वा समनं वा अन्नं वापि वनिपकं मुसावदेन वंसेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अतनम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नरो लड्ढं विनाशेति तं परभवतो मुखम् शहीदरे असन्तुतो वेसियसु पडुस्सति दिससु परदरिमेषु तं परभवतो मुखम् अतितायब्बानो पोसो अनितितिं वरुत्थानिं तस्सायस्सन सुप्पातीतं परभवतो मुखम् इस्सरसा विमानिसा कोथन्नसा सप्पादा निक्कं विगतं पक्युपत्थितं तं परभवतो मुखम् मित्तडुब्भि असन्तोषो तद्धो अतिमनिनारो सङ्गाहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभव उत्तामयवो ये पकसिता न चक्ष परभव होति कम्मन परभव होति एवं मे सुतं परभवन्तं पुरीशं मङ्गलानि कसर्वसोयन्नं परिपुच्छति तं सुनोमवाखोतावा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्दाशीली सभाशीली अनुत्थत च यो नारो अलसकुकोढपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वाजम्
जिन्नाथं गतयोपानम् आसन्तो न भारतीतं परभवतु मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसवादेन वञ्चेति तं परभवतु मुखम् बाहुभण्डे च सम्पन्ने अन्नपाने च भोजने अत्तनमुपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचचेति तं परभवतु मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरु लड्ढं लड्ढं विनाशति तं परभवतु मुखम् सेहिदारे असन्तुत्थो वेसियसु परुसति दिस्ससु परदरिमेषु तं परभवतु मुखम् अतितायोब्बानो पोसो हनिति तिम्बरुत्थानिं तसैस्सन सुप्पाति तं परभवतो मुखम् पत्थितं तं परभवतु मुखम् मित्तदुःखियसन्तोषो दग्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचचेति तं परभवतु मुखम् एते परभावा उत्तमयवो ये पकसित न चक्च परभावो होति कं मन परभावो होति एवं मे सुतं परभावन्तं पुरीशम् मङ्गलानि कासवासो यन्नं परिपुच्छति तं शृणोम वा खोता वा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् विद्याशीली सभाशीली अनुत्थत च यो नारो अलसकुकोधपन्नानो तं परभवतु मुखम् यो मतरं पीतारं वा जिन्नाकं गतयोपानं पौसन्तो न भारती तं परभवतु मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबकं मुसवादेन वञ्चेति तं परभवतु मुखम् बहुभण्डे च सम्पन्ने अन्नपाने च भोजने अत्तनम् उपजीवेति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो च यो नारु लड्ढं लड्ढं विनशेति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यासु परुसति दिशसु परदरिमेषु तं परभवतो मुखम् अतितयो बनोपो
स्थितिं वरुत्थानिं तस्य सनसुप्पातीतं परभवतो मुखम् ईश्वरस्य विमानि सा कोधन्ना सा सबदा निकं विगतं पक्षुपथितं तं परभवतो मुखम् मित्तदुःखी असन्तोषोऽथो आत्मानि नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्य पियो होति सन्ते न कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव मायवो ये पकसि तान जक्ष परभवो होति कं मन परभवो होति एवं मे सूतं परभवन्तं पुरीसम् मङ्गलानिकसबसो यन्नं परिपुच्छति तं सुनोमवाखोतावा असन्तस्य पियो होति सन्ते न कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्दाशीली सभाशीली अनुत्थता च यो नरो अलसकुकोधापन्नानो तं परभवतो मुखम् यो मतरं पितारं वा चिन्नकं गतयोब्बानं भोः सन्तो नाबारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसावडेन वंसेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य पियो होति सन्ते न कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् इति धुत्तो सुरधुत्तो अखधुत्तो च यो नरो लब्धं विनाशेति तं परभवतो मुखम् सेहिधरे असन्तुष्टो वेश्यासु पडुसति तिससु परडरीमेषु तं परभवतो मुखम् अतितायोपानोपोसो अनितिं वरुत्थानिं तस्यै सनसुप्पाति तं परभवतो मुखम् ईश्वरस्य विमानि सा कोधन्ना सा सबदा निकं विगतं पक्षुपथितं तं परभवतो मुखम् मित्तदुःखी असन्तोषोऽथो अतिमनिनारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्य पियो होति सन्ते न कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभवा उत्तमयवो ये पकसिता न जक्ष पराभवो होति कं मन परभवो
एवं निसूतं परभवन्तं पुरीशम् मङ्गलानि कसबसोऽयन्नं परिपुच्छति तं शृणोम वा खोतवा असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्राशीली सभाशीली अनुत्थत च यो नारो अलसको कोद्धापन्नानो तं परभवतो मुखम् यो मत्तरं पितरं वा जिन्नाकं गतयो वनं बहुसन्तो न भारति तं परभवतो मुखम् यो भ्रमणं वा समनं वा अन्नं वापि वनिबाकं मुसवादेन वंसेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजाने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते प्रियम् अस्तं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नरो लड्ढं लड्ढं विनसेति तं परभवतो मुखम् सही डरे असन्तुष्टो वेशियासु पडुस्सति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायोपानोपसो अनितिं वरुत्थानिं तसैस्सना सुप्पाति तं परभवतो मुखम् ईशारसविमानिस कोधन्नस सब्बदानिकं विघतं पथ्युपत्थितं तं परभवतो मुखम् मिट्टाडुभ्ये असन्तोषो थट्ठो अतिमनिनारो सङ्गाहं नदिगच्छति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव उत्त मायावो ये पकसिता न जक्षा पराभव होति कं मान परभवो होति एवं निसूतं परभवन्तं पुरीशम् मङ्गलानि कसबसोऽयन्नं परिपुच्छति तं शृणोम वा खोतवा असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थत च यो नारो अलसको कोधापन्ननो तं परभवतो मुखम् यो मत्तरं पितरं वा जिनकं गतयो वनं बहु
बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिपकं मुसवादेन वंसेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तनम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् धुट्टो सुरधुट्टो अक्खधुट्टो चायो नरो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यसु पडुस्सति दिस्ससु परदरिमेषु तं परभवतो मुखम् हतितायोपानोपोसो सनसुत्पातितं तं परभवतो मुखम् ईश्वरस्य विमानि सा कोधन्नस्य सब्बदानिकं विगतं पत्युपत्थितं तं परभवतो मुखम् मिट्टडुब्भी असन्तोषो थद्धो अतिमनिनारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभावा उत्तमायावो ये पकसिता न जक्ष परभवो होति कम्मान परभवो होति एवं मे सूतं परभावन्तं पुरीसं मङ्गलानि कसबासो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् मिद्दशीली सभाशीली अनुत्तता च यो नारो अलसकुकोधपन्ननो तं परभवतो मुखम् यो मत्तरं पितारं वाजिन्नकं गतयोपनं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबखं मुसवादेन वंसेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तनम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम्
सुरधुत्तो अक्खाधुत्तो चयोनारो लद्धं लद्धं विनाशेति तं परभवतो मुखम् सेहिदारे असन्तुत्तो वेश्यासु पडुस्सति दिशसु परधरिमेषु तं परभवतो मुखम् अतिथयोपनो पोसो अनितितिं वरुद्धनिं तस्सैसन सुपति तं परभवतो मुखम् ईशरस विमानिस क्रोधन्नस सपद निकं विगतं पच्युपत्थितां तं परभवतो मुखम् मिट्टाडुभ्भि असन्तोषो थद्धो अतिमानी नारो संगाहं नधिगच्छति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभवा उत्तमयवो ये पकशित न जक्का परभवो होति कम्मान परभवो होति एवं मे सूतं परभावन्तं पुरीशम् मङ्गलानि कसबसोयन्नं परिपुच्छति तं सुनोमवाखोथवा असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्राशीली सभाशीली अनुद्धतचयो नारो अलसकोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नाकं गठयोपानं बाहुसन्तो न भारति तं परभवतो मुखम् यो ब्रह्माणं वा समनं वा अन्नं वापि वनिपकं मुसवादेन वञ्चेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थिधुत्तो सुरधुत्तो अक्खाधुत्तो चयोनरो लड्ढं लड्ढं विनाश्यति तं परभवतो मुखम् सेहिदारे असन्तुत्तो वेश्यसु पडुस्सति दिशसु परधरिमेषु तं परभवतो मुखम् अतिथयोपनो पोसो अनितितिं वरुद्धनिं तस्सैसन सुपति तं परभवतो मुखम् ईशरस्य विमानिसा क्रोधन्नस्य सपद नित्यं विगतं पच्युपत्थितं तं परभवतो मुखम् मिट्टाडुभ्भि असन्तोषो थड्ढो अतिमनिनारो
असतं धम्मं रोचेति तं परभवतु मुखम् एते परभव उत्तामयवो ये पकसीता न जग परभव होती खम्मान परभव होती
पिता यो बरोसो अनितिथिं वरुद्धानिं कस्सैस्सना सुपर्तितं परभवतु ईश्वरसविवानि सा एवं ईसूथं परभवन्तं पुरीसं मङ्गलानि च सर्वसो यन्नं परिपुच्छति तं सुनोमवाहोतव आसङ्कस्सपियो संतेन पुरुते पियम् असतं रोचेतिकं परभवतो मुहम् नित्यसिनी सभासिनी अरुथका चयो नरो अरशको बोधपन्ननो तारं पितारं वा जिन्नकं रकायो बनम् पहु संतो न भारती तं परभवतो मुहम् यो ब्रह्मणं वा समनं वा अन्नं वा पीवनिबतं सावधिरवंसेति तं परभवतो मुहम् बहुभण्डे च सम्पन्ने
दुःखे घुट्टो सुराधुट्टो अक्खा घुट्टो चायो नारो लत्थं लत्थं विनाशेति तं परभवतो मुखम् सेहिदरे असन्तुष्टो वेसिरासु भरोसकी दिशासु वरदारी वेषु तं परभवतो मुखम् Takitayo bano poso aniki pimbarut kanin tassa isana supati तं परभवतो मुखम् ईश्वरस्यमिवानीचा कुधन्नस्य सपदा nityam vigatam pacchupathita तं परभवतो मुखम् nittadukkhili asanto